हरिः ॐ मा छन्दः प्रमाछन्दः प्रतिमा छन्दो अश्रेवयश्छन्दः पङ्क्तिश्छन्द उष्णिकछन्दो बृहते छन्दो नष्टपछन्दो विराट्छन्दो गायत्रे छन्दस्त्रिष्टपछन्दो जगदे छन्दः पृथिवी छन्दोऽन्तरिक्षं छन्दो द्यौश्छन्दः समाश्छन्दो नक्षत्राणि छन्दो वाक्छन्दो मनश्छन्दः त्रिखिश्छन्दो हिरण्यं छन्दो गौश्छन्दो जाच्छन्दो स्वच्छन्दः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा अम्बिके बालिके नमानयते कश्चन सा सस्त्यश्वकः सुभद्रिकान्तां पीलवासिनीम् ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम आहमजाने गर्भधमा त्वमजासि गर्भधम् गायत्रे त्रिष्टप जगत्यानुष्टपङ्क्त्या सह बृहत्युष्णेः ककुप्सोचेभिः शम्यन्तु त्वा द्विपदाजाश्चतुक्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः शोचेभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदैव्याः पूर्वे पन्थ मनोदृश्यधीरा अन्वालेभिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदयते दैवन्तदो सुप्तस्य तथैवैरे दूरङ्गमन् ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो जग्ने कृण्वन्ति विदधे कुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासो यस्मान्नरेते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भवेत्परिगृहीतममृतेन सर्वं येन जन्यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजो भोखे यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगो सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानेव जन्मनुक्ष्यान्ने नीयते भेषोभिर्वाजिन एव हृत्प्रतिष्ठन् जलजिरन् जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु।